ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನಾನೀಗ ನೂರು ಶ್ಲೋಕಗಳುಳ್ಳ ಸೌಂದರ್ಯ ಲಹರಿಯನ್ನು ಈಗಾಗಲೇ ಹತ್ತು ಭಾಗಗಳಾಗಿ ಮಾಡಿ ಹತ್ತು ಹತ್ತು ಶ್ಲೋಕಗಳು ಒಂದೊಂದು ರಾಗದಲ್ಲಿರುತ್ತೆ ಆ ರೀತಿಯಲ್ಲಿ ಈಗಾಗಲೇ ಹತ್ತು ವಿಡಿಯೋಗಳನ್ನ ಮಾಡಿದ್ದೇನೆ ಈಗ ಇನ್ನೊಂದು ರೀತಿ ಅದಕ್ಕಿಂತ ಸ್ವಲ್ಪ ಸುಲಭವಾಗಿರೋ ರೀತಿ ಹತ್ತತ್ತು ಶ್ಲೋಕಗಳು ಎಲ್ಲ ಒಂದೇ ರೀತಿ ಇರುತ್ತೆ ಕಲಿಯುವವರು ಇನ್ನೂ ಸುಲಭವಾಗಿ ಕಲ್ತ್ಕೊಳ್ಬೋದು ಹಾಗೆ ಹತ್ತತ್ತು ಶ್ಲೋಕಗಳ ಒಂದೊಂದು ಎಪಿಸೋಡನ್ನು ಮಾಡಿ ವಿಡಿಯೋ ಮಾಡ್ತಾಯಿದ್ದೇನೆ ಕಲಿಯಲು ಇಚ್ಛೆ ಇರೋರು ಸುಲಭವಾಗಿ ಕಲ್ತ್ಕೊಳ್ಬೋದು ಇದರ ಜೊತೆ ಶಿವ ಶಕ್ತಿಯಾಯುಕ್ತೋ ಯದಿ ಭಗವತಿ ಶಕ್ತ प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अत स्त्वामाराधिं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतः पुण्य प्रभवति तनीयांसं पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानय विकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरसंक्षुदैनं भजति भसितोद्धूलनविधिम् अविद्यानामन्तः तिमिरमिहिरद्वीपनगरी जडानां चैतन्यः श्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्म जलधो निमाग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवरा भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीम् पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनाम् अप्यन्तः प्रभवति हि मोहाय महताम् धनुः पुष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तु मलयमरुदायो धनरथः तथापेक सर्वं हिमगिरिसुते कामपि कृपा अपाङ्ग ते लब्ध्वा जगदिदमनङ्गो विजयते कर्णत कांची दामा करी कलभ कुंभस तननदा परिक्षिणा मध्य परिनत शरचंद्रवदना धनुर्बाणान पाशम स्रोनि मपिदा धाना करतलई ही पुरस्ताद आस्ताम नह पुरमति सुधासिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचनचिदानन्दलहरीम् महिमूलाधारे कमी मणिपूरे हुतव स्थित स्वाधिष्ठाने हृद मृतम आकाश सकलमी भिवा कुलपथम सहस्रारे पद सहसी विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमः सः अवाप्य भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं ಸ್ವೀ ಕುಂಡೇ ಕುಹರಿಣಿ. ಧನ್ಯವಾದಗಳು ಆಸಕ್ತಿ ಇರುವವರು ಇದನ್ನು ಕೇಳಿ ಕೇಳಿ ಹಾಡಿ ಹಾಡಿ ಕಲ್ತ್ಕೊಳ್ಬಹುದು